श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे நமஹ. கீழக ஸ்தோத்திரத்துல 8வது ஸ்லோகம். ததாதி பிரதிகிருண்ணாதி. ददाति प्रतिगृह्णाति। ददाति प्रतिगृह्णाति। नान्यथैषा प्रसीदति। नान्यथैषा प्रसीदति। नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन। इत्थं रूपेण कीलेन। इत्थं रूपेण कीलेन। महादेवेन कीलितम्। महादेवेन कीलितम्। महादेवेन कीलितम्। ददाति प्रतिगृह्णाति। ददाति प्रतिगृह्णाति। ददाति प्रतिगृह्णाति। नान्यथैषा प्रसीदति। नान्यथैषा प्रसीदति। नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन। इत्थं रूपेण कीलेन। इत्थं रूपेण कीलेन। महादेवेन कीलितम्। महादेवेन कीलितम्। महादेवेन कीलितम्। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। इत्थं रूपेण कीलेन महादेवेन कीलितम्। इत्थं रूपेण कीलेन महादेवेन कीलितम्। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। इत्थं रूपेण कीलेन महादेवेन कीलितम्। इत्थं रूपेण कीलेन महादेवेन कीलितम्। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थं रूपेण कीलेन महादेवेन कीलितम्। योनिष्कीलां विधायैनां। योनिष्कीलां विधायैनां। योनिष्कीलां विधायैनां। नित्यं जपति सुस्फुटम्। नित्यं जपति सुस्फुटम्। नित्यं जपति सुस्फुटम्। ससिद्धः सगणस्तोऽपि। ससिद्धः सगणस्सोऽपि। ससिद्धः सगणस्सोऽपि। गन्धर्वो जायते वने। गन्धर्वो जायते वने गन्धर्वो जायते वने। योनिष्कीलां विधायैनां। यो निष्कीलां विधायैनां यो निष्कीलां विधायैनां। नित्यं जपति सुस्फुटम्। नित्यं जपति सुस्फुटम् नित्यं जपति सुस्फुटम्। ससिद्धः सगणस्तोऽपि। ससिद्धः सगणः सोऽपि ससिद्धः सगणः सोऽपि। गन्धर्वो जायते वने। गन्धर्वो जायते वने गन्धर्वो जायते वने। இந்த இடத்துல கந்தர்வோ ஜாயத்தே அவனே அப்படின்னு இருக்கும். ஆனா நம்ம சேர்த்து படிக்கிறச்ச வனேன்னு படிச்சுடுவோம். படிக்கும்போது அப்படிதான் படிச்சாகணும், வேற வழி கிடையாது. ஆனா நம்ம மனசுல இப்படி வச்சுக்கணும், ஜாயத்தே அவனேன்னு மனசுல வச்சுக்கணும். ஜஸ்ட் தெரிஞ்சுக்கிறதுக்காக சொல்றேன். அந்த எஸ் வர இடத்துல ஆ ஒரு சவுண்ட் கரெக்டானா? அதுதான் அந்த மறைஞ்சு ருத்ரத்துல கூட வருது, ருத்ரத்துல கூட வருது. அதேதான் இங்கே அவனேங்கிறது தான் சேர்த்து சொல்லச்ச வனேங்கிற மாதிரி தெரியும், ஆனா அது அவனேன்னு அர்த்தம். அதுக்காக யோனி முழு ரெண்டு பாதங்கள் சொல்றேன். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகணஸ்தோபி கந்தர்வோ ஜாயதே வனே. நச்சைவாப்யடதஸ்தஸ்ய. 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 भयं क्वापि हि जायते। भयं क्वापि अजायते। भयं क्वापि அஜாயத்தே வேண்டாம், குவாபி he ஜாயத்தேன்னா நான் முன்னாடியே இருக்கு. நச்சைவாப்யடதஸ்தஸ்யங்கிறது நான் இருக்கு. அதனால பயம் குவாபி he ஜாயதே. பயம் குவாபி he ஜாயதே, பயம் குவாபி he ஜாயதே. நாபமிருத்யுவசம் யாதி. நாபமிருத்யுவசம் யாதி, நாபமிருத்யுவபம் வசம் யாதி. மிருதோ மோக்ஷமவாப்னுயாத். மிருதோ மோக்ஷமவாப்னுயாத், மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய. ந சைவாப்யடதஸ்தஸ்ய, ந சைவாப்யடதஸ்தஸ்ய. பயம் குவாபி he ஜாயதே. பயம் குவாபி he ஜாயதே, பயம் குவாபி he ஜாயதே. நாபமிருத்யுவசம் யாதி. நாபமிருத்யுவசம் யாதி, நாபமிருத்யுவசம் யாதி. மிருதோ மோக்ஷமவாப்னுயாத். மிருதோ மோக்ஷமவாப்னுயாத், மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே. ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே, ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே. நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். நாபமிருத்யு வசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத், நாபமிருத்யு வசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே. ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே, ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே. நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத், நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே. நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே, நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே, நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத். ஞாத்வா பிராரப்ய குர்வீத. ஞாத்வா பிராரப்ய சரிதானே? அடுத்த ஸ்லோகம் தான் சொல்லணும் இல்லையா? ஆமா, ஆமாங்கண்ணா, கரெக்ட் தான். கரெக்ட் கரெக்ட் தான். ஞாத்வா பிராரப்ய குர்வீத. ஞாத்வா பிராரப்ய குர்வீத, ஞாத்வா பிராரப்ய குர்வீத. யகுர்வாணோ வினஷ்யதி. யகுர்வாணோ வினஷ்யதி, யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னம். ததோ ஞாத்வைவ சம்பன்னம், ததோ ஞாத்வைவ சம்பன்னம். இதம் பிராரப்யதே புதைஹி. இதம் பிராரப்யதே, இதம் பிராரப்யதே புதைஹி, இதம் பிராரப்யதே புதைஹி. ஞாத்வா பிராரப்ய குர்வீத. ஞாத்வா பிராரப்ய குர்வீத, ஞாத்வா பிராரப்ய குர்வீத. யகுர்வாணோ வினஷ்யதி. யகுர்வாணோ வினஷ்யதி யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னம். ததோ ஞாத்வைவ சம்பன்னம் ததோ ஞாத்வைவ சம்பன்னம். இதம் பிராரப்யதே புதைஹ. இதம் பிராரப்யதே புதைஹ இதம் பிராரப்யதே புதைஹ. ஞாத்வா பிராரப்ய குர்வீத ஹ்யகுர்வாணோ வினஷ்யதி. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராப்யதே புதைஹ. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராப்யதே புதைஹ. பிராரப்யதே புதைஹ. பிராரப்யதே புதைஹ பிராரப்யதே புதைஹ. ஞாத்வா பிராரப்ய குர்வீத ஹ்யகுர்வாணோ வினஷ்யதி. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ஞாத்வா பிராரப்ய குர்வீத ஹ்யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராரப்யதே புதைஹ. ஞாத்வா பிராரப்யதே குர்வீத. ஞாத்வா பிராரப்ய குர்வீத யகுர்வாணோ வினஷ்யதி. ததோ ஞாத்வைவ சம்பன்னமிதம் பிராப்யதே புதஹ புதைஹ. பிராரப்யதே புதைஹ. பிராரப்யதே புதைஹ பிராரப்யதே புதைஹ. சௌபாக்யாதி ச யத்கிஞ்சித். சௌபாக்யாதி ச யத்கிஞ்சித். சௌபாக்யாதி ச யத்கிஞ்சித். திருஷ்யதே லலனாஜனே. திருஷ்யதே லலனாஜனே. திருஷ்யதே லலனாஜனே. தத்சர்வம் தத்பிரசாதேன. தத்சர்வம் தத்பிரசாதேன. தத்சர்வம் தத்பிரசாதேன. தேன ஜாப்யமிதம் சுபம். தேன ஜாப்யமிதம் சுபம். தேன ஜாப்யமிதம் சுபம். சௌபாக்யாதி ச யத்கிஞ்சித். சௌபாக்யாதி ச யத்கிஞ்சித். சௌபாக்யாதி ச யத்கிஞ்சித். திருஷ்யதே லலனாஜனே. திருஷ்யதே லலனாஜனே. திருஷ்யதே லலனாஜனே. தத்சர்வம் தத்பிரசாதேன. தத்சர்வம் தத்பிரசாதேன. தத்சர்வம் தத்பிரசாதேன. தேன ஜாப்யமிதம் சுபம். தேன ஜாப்யமிதம் சுபம். தேன ஜாப்யமிதம் சுபம். சௌபாக்யாதி ச யத்கிஞ்சித் திருஷ்யதே லலனாஜனே. सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम्। शनैस्तु जप्यमानेऽस्मिन्। शनैस्तु ஜப்ய, நான் ஜாப்யன்னு போட்டிருக்கீங்க, நான் ஒரு நிமிஷம் திருத்திக்கிறேன். शनैस्तु जप्यमानेऽस्मिन्। शनैस्तु जप्यमानेऽस्मिन्। स्तोत्रे सम्पत्तिरुच्चकैः। स्तोत्रे सम्पत्तिरुच्चकैः। स्तोत्रे सम्पत्तिरुच्चकैः। भवत्येव समग्रापि। भवत्येव समग्रापि। भवत्येव समग्रापि। ततः प्रारभ्यमेव तत्। ततः प्रारभ्यमेव तत्। ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन्। शनैस्तु जप्यमानेऽस्मिन्। शनैस्तु जप्यमानेऽस्मिन्। स्तोत्रे सम्पत्तिरुच्चकैः। स्तोत्रे सम्पत्तिरुच्चकैः। स्तोत्रे सम्पत्तिरुच्चकैः। भवत्येव समग्रापि। भवत्येव समग्रापि। भवत्येव समग्रापि। ततः प्रारभ्यमेव तत्। ततः प्रारभ्यमेव तत्। ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः। सम्पत्तिरुच्चकैः। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्राप्यमेव तत्। ततः प्रारभ्यमेव तत्। प्रारभ्यमेव तत्। ततः प्रारभ्यमेव तत्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन। ऐश्वर्यं यत्प्रसादेन। ऐश्वर्यं यत्प्रसादेन। सौभाग्यारोग्यसम्पदः। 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 शत्रुहानिः परो मोक्षः। शत्रुहानिः परो मोक्षः। शत्रुहानिः परो मोक्षः। स्तूयते सा न किं जनैः। स्तूयते सा न किं जनैः। स्तूयते सा न किं जनैः। ऐश्वर्यं यत्प्रसादेन। ऐश्वर्यं यत्प्रसादेन। ऐश्वर्यं यत्प्रसादेन। सौभाग्यारोग्यसम्पदः। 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 शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः। இந்த ஸ்லோகங்களை வரிசையா சொல்லிடுறேன். ததாதி பிரதிகிருண்ணாதி நான்யதைஷா பிரசீததி இத்தம் ரூபேண கீலேன மகாதேவேன கீலிதம் யோனிஷ்கீலாம் விதாயைனாம் நித்யம் ஜபதி சுஸ்புடம். சசித்தः சகனः சோபி கந்தர்வோ ஜாயதே வனே ந சைவாப்யடதஸ்தஸ்ய பயம் குவாபி he ஜாயதே நாபமிருத்யுவசம் யாதி மிருதோ மோக்ஷமவாப்னுயாத் ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सा न किं जनैः इति भगवत्याः कीलकस्तोत्रं श्रीजगदम्बार्पणमस्तु. वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं. गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः.